श्रीहरि श्रीविष्णुसहस्रनामस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओं श्री परमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ओं विश्वं विष्णुरुष्टकारो भूतभव्यो भवत्प्रभुः भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी केतुर्घ्नोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोऽपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तुष्टः स्थाविष्टः स्थाविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतात्रिकुब्धामा पवित्रं मङ्गलं परम् ईशानः प्रणदः प्रणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः कुत्रात्मवान् सुरेशः शरणं शर्म श्रुताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः ऋषाकप्रमी आत्मा सर्वयोगविनिधृतः वस्त्रसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा ऋषाकृतिः रुद्रो भौशुरा बभ्रुविश्वयोनिः चुचुश्रावः अमृतः शाश्वतः तणुर्वरारोहो महातपः सर्वगः सर्वविद्वान्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुराष्ट्रचतुर्भुजः भ्राजुष्णुर्भोजनं भोक्ता सैष्णुर्जगदादिजः अनघो विजयो जेतांशयोनिः पुनरसुः उपेन्द्रो वामनः परांशुर्मोघः शुचिरोजितः अतीन्द्रः संग्रह सर्गोधुतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपुः श्रीमान् मे आत्मा महादृध्रुः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः तपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मषणः शाता विश्रुतात्मा सुरार्यः गुरुर्गुरोत्तमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषः त्रग्वी वाचस्पतिरुदारधीः अग्रणिर्ग्रामणीः श्रीमन्यायो नेता समीरणः सहस्रमूर्ध्रा विश्वात्मा सहस्रक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वही नरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृविशो भुगुभुः सत्कर्ता सत्रुतः साधुर्युः नारायणनरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृचुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः ऋषाहि ऋषभो विष्णुषपर्वा ऋषोदरः वर्धनो वर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो सुदोसुः नैकरूपो बृहद्रूपः शिपेष्टः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्कराद्युतिः अमृतांशोद्भवो भानुः शाबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिपृथ्विगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तचेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो रुषः
क्रोधः क्रोधकुत्कर्ता शोभावृमहीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निद्राधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्योर्दो वायुवाहनः वासुदेवो बृहद्भानुरातिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मिरभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिर्धोर्धात्मा महक्षगरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्तमृत्युञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान्मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो स्थानः संस्थानः स्थानदो ध्रुवः प्रर्धीः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणदः प्रणवः पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वैर्धोक्षजः ऋतुः दर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टो भूर्धर्मयुपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षमः समीहनः यज्ञैज्यो महेज्यश्च कतुः सतरं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्धारणः स्वापनः स्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मकुद्धर्मी सदसत्क्षरं क्षरम् अविज्ञाता सत्रांशुर्धाता कुत्रक्षणः गभस्तिनेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरजित्पुरसत्तमः विनयो जयः सत्यसन्धो दशार्हिः सात्वतां पतिः जीवो नेता साक्षी मुकुन्दो मितविक्रमः अम्भो निधृन्तात्मा महो दधिशोऽन्तकः अजो महार्हिः स्वाभाव्योचितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महशृङ्गः कृतान्तक्रोत् महावराहो गोविन्दः सुषेणः कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णोरूढः सङ्कृष्णोच्युतः वर्णो वारणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सैष्णुर्गतसत्तमः सुधन्वा कण्डपरशुद्धारणो द्रवणप्रदः दिविस्पृक्सरोद्रुग्व्यासो वाचस्पत्रयो निजः त्रिसाम सामगः सामा निर्वाणं भेषजं भेषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः त्रट्टा कुमुदः कोलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छुवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः शेषः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षः स्वङ्गः च्युतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चन संशयः उदीर्णः सरतचक्षुर्णीशः शाश्वतस्थिरः भूषयो भूषणो भूतृविशोकः शोकनाशनः अर्चिष्मा निश्चितः कुम्भो शुद्धात्मा विशोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशवः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः
अनिरुद्धेशोपरविष्णुर्वीरोऽनन्तो धनुञ्जयः ब्रह्मण्यो ब्रह्मकुद्ब्रह्म ब्रह्म ब्रह्मवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोर्गः महाकर्तुर्महायज्वा महायज्ञो महाविः स्तव्यः स्तोप्रियः स्तोत्रं तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनामयः मनोजवतीर्थकरो सुरेता सुप्रदः वसुप्रदो वासुदेवो वसुरसुमना हविः सद्गतिः सत्रुतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो था पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकर्मूर्तिर्व्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः किम् एतत्पदमन्युत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्छन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामीत् लोकद्भुक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजोरुषो धुतिधरः सर्वक्षत्रभृतां वरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्त्रिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्म महाकर्म कृतकर्म कृतागमः उद्भवः सुन्दरः सुन्दोरत्नाभः सुरोचनः अर्को वजस्तनः शृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतोपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजिच्छत्रुतापनः न्याग्रोधोदुम्बरो शुद्धचणुरान्ध्रनिशोदनः सहस्रार्चिः सप्ताज्यूहः सप्तयुधः सप्तवाहनः अमूर्तिरणघो चिन्त्यो भयकृद्भयनाशनः अणुभृत्कृशः स्थूलो गुणभिर्निर्गुणो महान् अधृतः सुधृतः स्वास्यः प्रग्वांशोंशोर्धनः भारभृत्खाथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसाहो नियन्ता नियमो यमः सत्त्वात्मात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हिः प्रियाकृत्प्रीतिवर्धनः विहासगतिर्ज्योतिः सुरुचुर्हृद्भुगुभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हृद्भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामश्री लोकाधिष्ठानमद्भुतः सनासनाततमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्ति कृस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशुलो दक्षो दक्षिणः क्षमणाम्बरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमनुर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरोरचनाङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तत्थाचारः प्रणदः प्रणवः प्रणः प्रमाणं प्रणल्यः प्रणभृत्प्रणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुत्तारः सविता प्रपितामहः यज्ञो यज्ञपतिरज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृध्यग्नि यज्ञभृग्यज्ञसाधनः
यज्ञान्तकृध्यग्निगुह्यमन्नमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिजा पापनाशनः शङ्खाभृन्नन्दकी चक्री शाङ्गधन्वगदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणाविधः। कृष्णार्पणमस्तु कृष्णार्पणमस्तु कृष्णार्पणमस्तु। कृष्णं वन्दे जगद्गुरुं